मङ्गलदेवताः ॐ उपश्वासय पृथिवीमुदद्यां पुरुत्रा ते मनुतां विष्ठितं जगत् सतन्दुभे सजोरिन्द्रेण देवैर्दोराद्वेजो अपसेधशत्रून् आक्रन्दय बलमोजो न आधानिष्टनिः दुरिता बाधमानः अपप्रोधसन्दुभे दुच्छनाकुम् इत इन्द्रस्य मुष्टिरसि वीडयस्व आमोरज प्रत्यावर्तजेमाः केतुमद्वन्द्वभिर्वावदीति समश्वपर्णाश्चरन्ति दोनरोऽस्माकमिन्द्ररथिनो जयन्तु यथा हतद्वसवो गौर्यञ्चित्प्रदिशिता ममुञ्चतायजत्राः एवा त्वमस्मत्प्रमुञ्चाव्यगम् हः प्राता अर्यज्ञे प्रतरान्न आयुः ॐ एतेन वारमन वारमेत एतेन वारम पारम पारमन वारमेत एतेन वारम पारम् अनवारम पारम पारमन वारमन वारम पारम् प्रप्रापारमन वारमन वारम पारम् प्रा अपारम् प्रप्रापारम पारम् प्रप्लवन्ते प्लवन्ते प्रापारम पारम् प्रप्लवन्ते प्रप्लवन्ते प्लवन्ते प्रप्रप्लवन्ते ये ये प्लवन्ते प्रप्रप्लवन्ते ये प्लवन्ते ये ये प्लवन्ते प्लवन्ते ये संवत्सरगुं संवत्सरं ये प्लवन्ते प्लवन्ते ये संवत्सरम् ये संवत्सरगुं संवत्सरं ये ये संवत्सरमुपजन्त्युपजन्ति संवत्सरं ये ये संवत्सरमुपजन्ति संवत्सरमुपजन्त्युपजन्ति संवत्सरगुं संवत्सरमुपजन्ति यद्यदुपजन्ति संवत्सरगुं संवत्सरमुपजन्ति यत् संवत्सरमिति संवत्सरम् उपजन्ति यद्यदुपजन्त्युपजन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यदुपजन्त्युपजन्ति यद्बृहद्रथन्तरे उपजन्तीत्युपयन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वर्जेयुरन्वर्जेयुर्बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वर्जेयुः बृहद्रथन्तरे अन्वर्जेयुरन्वर्जेयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वर्जेयुर्यथा यथान्वर्जेयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वर्जेयुर्यथा बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वर्जेयुर्यथा यथान्वर्जेयुरन्वर्जेयुर्यथा मध्ये मध्ये यथान्वर्जेयुरन्वर्जेयुर्यथा मध्ये अन्वर्जेयुरित्यनु अर्जेयुः यथा मध्ये मध्ये यथा यथा मध्ये समुद्रस्य समुद्रस्य मध्ये यथा यथा मध्ये समुद्रस्य मध्ये समुद्रस्य समुद्रस्य मध्ये मध्ये समुद्रस्य प्लवम् प्लवगुम् समुद्रस्य मध्ये मध्ये समुद्रस्य प्लवम् समुद्रस्य प्लवम् प्लवगुम् समुद्रस्य समुद्रस्य प्लवमन्वर्जेयुरन्वर्जेयुः प्लवगुम् समुद्रस्य समुद्रस्य प्लवमन्वर्जेयुः प्लवमन्वर्जेयुरन्वर्जेयुः प्लवम् प्लवमन्वर्जेयुस्तादृक्तादृगन्वर्जेयुः प्लवम् प्लवमन्वर्जेयुस्तादृग् अन्वर्जेयुस्तादृक्तादृगन्वर्जेयुरन्वर्जेयुस्तादृक्तत्तत्तादृगन्वर्जेयुरन्वर्जेयुस्तादृक्तत् अन्वर्जेयुरित्यनु अर्जेयुः तादृक्तत्तत्तादृक्तादृक्तदनुत्सर्गमनुत्सर्गम् तत्तादृक्तादृक्तदनुत्सर्गम्
तदनुत्सर्गमनुत्सर्गं तत्तदनुत्सर्गं बृहद्रथन्तराभ्याम् तराभ्यामनुत्सर्गं तत्तदनुत्सर्गं बृहद्रथन्तराभ्याम् अनुत्सर्गं बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गं बृहद्रथन्तराभ्यामित्वेत्त्वा बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गं बृहद्रथन्तराभ्यामित्वा अनुत्सर्गमित्यनुत् सर्गम् बृहद्रथन्तराभ्यामित्वेत्त्वा बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामित्त्वा प्रतिष्ठाम् प्रतिष्ठामित्ता बृहद्रथन्तराभ्याम् बृहद्रथन्तराभ्यामित्त्वा प्रतिष्ठाम् बृहद्रथन्तराभ्यामिति बृहत् रथन्तराभ्याम् यित्त्वा प्रतिष्ठाम् प्रतिष्ठामित्वेत्त्वा प्रतिष्ठाम् गच्छन्ति गच्छन्ति प्रतिष्ठामित्वेत्त्वा प्रतिष्ठाम् गच्छन्ति प्रतिष्ठाम् गच्छन्ति गच्छन्ति प्रतिष्ठाम् प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति प्रतिष्ठाम् प्रतिष्ठाम् गच्छन्ति सर्वेभ्यः प्रतिष्ठामिति प्रतिस्थाम् गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै वै एभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै सर्वेभ्यो वै वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः कामेभ्यो वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः वै कामेभ्यः कामेभ्यो वै वै कामेभ्यः सन्धिः सन्धिः कामेभ्यो वै वै कामेभ्यः सन्धिः कामेभ्यः सन्धिः सन्धिः कामेभ्यः कामेभ्यः सन्धिर्दुहे दुहे सन्धिः कामेभ्यः कामेभ्यः सन्धिर्दुहे सन्धिर्दुहे दुहे सन्धिः सन्धिर्दुहे तत्तद्दुहे सन्धिः सन्धिर्दुहे तत् सन्धिरिति सन्धिः दुहे तत्तद्दुहे दुहे तद्यजमाना यजमानास्तद्दुहे दुहे तद्यजमानाः तद्यजमाना यजमानास्तत्तद्यजमानाः सर्वान् सर्वान् यजमानास्तत्तद्यजमानाः सर्वान् यजमानाः सर्वान् सर्वान् यजमाना यजमानाः सर्वान् कामान् कामान् सर्वान् यजमाना यजमानाः सर्वान् कामान् सर्वान् कामान् कामान् सर्वान् सर्वान् कामान् वा कामान् सर्वान् सर्वान् कामान् वा कामानवाव कामान् कामानवरुन्धते रुन्धते व कामान् कामानवरुन्धते अवरुन्धते रुन्धते वावरुन्धते रुन्धत इति रुन्धते ॐ तं काले काल आगते यजते ब्रह्मवादिनो वदन्ति सत्त्वाद्धर्युस्यात् यो यतो यज्ञम् प्रयुङ्क्ते तदेनम् प्रतिष्ठापयतीति वाताद्वाद्धर्युर्यज्ञम् प्रयुङ्क्ते देवा गातुविदो गातुम् वित्ता गातुमितेत्याह यत एव यज्ञम् प्रयुङ्क्ते तदेनम् प्रतिष्ठापयति प्रतिष्ठति प्रजया पशुभिर्यजमानः ॐ आयुष्पन्तम् वर्चस्वन्तम् अथो अधिपतिम् विशाम् अस्याः पृथिव्या अध्यक्षम्
इममिन्द्रवृषभम् कृणो पोष्टः पोषेण मह्यम् दीर्घायुत्वाय शतशारदाय शतकम् शरद्भ्य आयुषे वर्चसे जीवात्वयि पुण्याय एतेन वै देवा जयित्वा निजित्वा यम् काम कामयम् ततमाप्नुवन् यम् कामम् कामयते तमेतेनाप्नोति पृथ्वी सुवर्चा युवतिः सजोषाः पौर्णमास्युदगाच्छोभमाना आप्याययन्ति दुरितानि विश्वा रुन्दुहाञ्जमानाय यज्ञम् रज्ञास्त्वहव्यैर्नवसोपसज्य मित्रम् देवम् मित्रधेयम् नो अस्तु अनुराधान हविषा वर्धयन्तः शतरञ्जीवेम शरदः सवीराः नमो नमो भवति जायमानोऽन्नाङ्केतुर्हसा मेत्यग्रे भागम् देवेभ्यो विदधात्याजम् प्रचन्द्रमास्तिरति दीर्घमायुः ॐ साङ्ग्रहण्येष्ट्यायजते इमाञ्जनतागुम् सङ्गृह्णानीति द्वादशारत्नैरशना भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रम् भवति चित्रम् वा एतत्कर्म यदश्वमेधः समध्यै ॐ स्वस्ति।